जगन्मङ्गलकवचस्तोत्रम् श्रीगणेशाय नमः। श्रीराधारमणाय नमः। श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः। ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा। मया दत्तं च धर्माय तेन नारायणर्पये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने। अतिगुह्यतमं शुद्धं परं स्नेहाद् वदाम्यहं यद् श्रुत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च। एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्छन्दश्च सावित्री देवो नारायणः स्वयं। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ राधेशो मे शिरः पातु कण्ठं राधेश्वरः स्वयं। गोपीशश्चक्षुषी पातु तालुं च भगवान् स्वयं। गण्डयुग्मं च गोविन्दः कर्णयुग्मं च केशवः। गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः। वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः। नाभिं पातु पद्मनाभः कङ्कालं कंससूदनः। पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं। पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं। नासां च नखरं पातु नरसिंहः स्वयं प्रभुः। सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः। प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं। पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः। पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं। अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं। जलस्थले चान्तरिक्षे स्वप्ने जागरणे तथा। पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स। कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम्। इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोके वासमुत्तमम्। इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः। श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः। ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा। मया दत्तं च धर्माय तेन नारायणर्पये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने। अतिगुह्यतमं शुद्धं परं स्नेहाद् वदाम्यहं यद् श्रुत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च। एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्छन्दश्च सावित्री देवो नारायणः स्वयं। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ राधेशो मे शिरः पातु कण्ठं राधेश्वरः स्वयं। गोपीशश्चक्षुषी पातु तालुं च भगवान् स्वयं। गण्डयुग्मं च गोविन्दः कर्णयुग्मं च केशवः। गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः। वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः। नाभिं पातु पद्मनाभः कङ्कालं कंससूदनः। पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं। पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं। नासां च नखरं पातु नरसिंहः स्वयं प्रभुः। सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः। प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं। पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः
पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयम् अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जलस्थले चान्तरिक्षे स्वप्ने जागरणे तथा पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम् इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोके वासमुत्तमम् इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः। श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः। ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा मया दत्तं च धर्माय तेन नारायणर्पये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद् वदाम्यहं यद् श्रुत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्छन्दश्च सावित्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ राधेशो मे शिरः पातु कण्ठं राधेश्वरः स्वयं गोपीशश्चक्षुषी पातु तालुं च भगवान् स्वयं गण्डयुग्मं च गोविन्दः कर्णयुग्मं च केशवः गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः नाभिं पातु पद्मनाभः कङ्कालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासां च नखरं पातु नरसिंहः स्वयं प्रभुः सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जलस्थले चान्तरिक्षे स्वप्ने जागरणे तथा पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम् इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोके वासमुत्तमम् इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः। श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः। ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा मया दत्तं च धर्माय तेन नारायणर्पये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद् वदाम्यहं यद् श्रुत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्छन्दश्च सावित्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ राधेशो मे शिरः पातु कण्ठं राधेश्वरः स्वयं गोपीशश्चक्षुषी पातु तालुं च भगवान् स्वयं गण्डयुग्मं च गोविन्दः कर्णयुग्मं च केशवः गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः
नाभिं पातु पद्मनाभः कंकालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासां च नखरं पातु नरसिंहः स्वयं प्रभुः सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयम् अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जलस्थले चान्तरिक्षे स्वप्ने जागरणे तथा पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम् इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोके वासमुत्तमम् इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः। श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः। ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा मया दत्तं च धर्माय तेन नारायणर्पये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद् वदाम्यहं यद् श्रुत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्छन्दश्च सावित्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ राधेशो मे शिरः पातु कण्ठं राधेश्वरः स्वयं गोपीशश्चक्षुषी पातु तालुं च भगवान् स्वयं गण्डयुग्मं च गोविन्दः कर्णयुग्मं च केशवः गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः नाभिं पातु पद्मनाभः कंकालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासां च नखरं पातु नरसिंहः स्वयं प्रभुः सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयम् अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जलस्थले चान्तरिक्षे स्वप्ने जागरणे तथा पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम् इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोके वासमुत्तमम् इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः। श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः। ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा मया दत्तं च धर्माय तेन नारायणर्पये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद् वदाम्यहं यद् श्रुत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्छन्दश्च सावित्री
देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ राधेशो मे शिरः पातु कण्ठं राधेश्वरः स्वयं। गोपीशश्चक्षुषी पातु तालुं च भगवान् स्वयं। गण्डयुग्मं च गोविन्दः कर्णयुग्मं च केशवः। गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः। वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः। नाभिं पातु पद्मनाभः कङ्कालं कंससूदनः। पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं। पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं। नासां च नखरं पातु नरसिंहः स्वयं प्रभुः। सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः। प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं। पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः। पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयम्। अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं। जलस्थले चान्तरिक्षे स्वप्ने जागरणे तथा। पातु वृन्दावनेशश्च मां भक्तं शरणागतम्। इति ते कथितं वत्स कवचं परमाद्भुतं। सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम्। इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोके वा समुत्तमम्। इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः। श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं। पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः। ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं। श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा। मया दत्तं च धर्माय तेन नारायणर्पये। ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने। अतिगुह्यतमं शुद्धं परं स्नेहाद् वदाम्यहं। यद् श्रुत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च। एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। ऋषिश्छन्दश्च सावित्री देवो नारायणः स्वयं। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ राधेशो मे शिरः पातु कण्ठं राधेश्वरः स्वयं। गोपीशश्चक्षुषी पातु तालुं च भगवान् स्वयं। गण्डयुग्मं च गोविन्दः कर्णयुग्मं च केशवः। गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः। वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः। नाभिं पातु पद्मनाभः कङ्कालं कंससूदनः। पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं। पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं। नासां च नखरं पातु नरसिंहः स्वयं प्रभुः। सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः। प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं। पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः। पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयम्। अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं। जलस्थले चान्तरिक्षे स्वप्ने जागरणे तथा। पातु वृन्दावनेशश्च मां भक्तं शरणागतम्। इति ते कथितं वत्स कवचं परमाद्भुतं। सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम्। इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोके वा समुत्तमम्। इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः।